सर्वे न सन्ति। विवेकानंद अस्ति। अत्ता अत्र निमज्जति अत्र अहम दिवसकं प्रलोकय मा पथिः रात्र्यन्धक शय्यायां मम निमङ्क्षसि। पूर्ववृत्तान्तः मया उक्तः अस्ति। पथिकः कश्चन रात्रिकाले वस्तुं स्थानं प्रार्थितवान्। तद् गृहिणी तत् स्थानं प्रदत्तवती। तदा सः तत्रैव स्थितः। तत्प्रसङ्गे तेन साकम् एवं सम्भाषणं करोति तद् गृहिणी। अत्ता, अत्ता नाम श्वश्रूः। श्वश्रूः अत्ता। अत्ता अत्र निमज्जति, अत्र शयनं करोति। निमज्जति इति शब्दस्य वस्तुतः किमुच्यते? निमग्नतामेव प्राप्नोति इत्यर्थः। जले मग्नः इत्यस्य अर्थः कः? जलस्य अन्तः प्रविशति, न दृश्यते। एषापि तथैव। शेते चेत् भूमिवत् दृश्यते इत्यर्थः। तथा निष्पन्दतया शयनं करोति। एकवारं शयनं करोति चेत् बाह्यं किमपि न ज्ञायते इत्यर्थः। निमज्जति, तत्रैव मग्नतां प्राप्नोति। अत्ता अत्र निमज्जति। अत्र अहम्, एवं सा तत् स्थानं प्रदर्शयन्ती एव कथयति। अत्र अत्ता निमज्जति, अत्र अहं शयनं करिष्यामि इत्यर्थः। दिवसे एव भवान् प्रलोकय पश्यतु। सायंकाल किञ्च अवशिष्टः अस्ति, सम्प्रति एव पश्य। प्रकाशः अस्ति, इदानीं पश्यतु। हे पथिका रात्र्यन्धका, हे पथिका रात्र्यन्धका। रात्र्यन्धकः नाम सूर्यास्तकालानन्तरं केषांचित् जनानां दर्शनसामर्थ्यं न भवति, अन्धता भवति। केचन तादृशाः सन्ति। सूर्यः यदा अस्तं गच्छति ततः परं ते अन्धा। सूर्योदये सति पुनः दृश्यते। रात्र्यन्धाः इति उच्यन्ते। एषा सम्बोधयति तं। रात्र्यन्धो वा न ज्ञायते, तथा सम्बोधयति एषा। रात्र्यन्धका पथिका, रात्रौ तव सम्यक् न दृश्यते। कुत्र किम् अस्ति, किम् अस्ति, कः अस्ति, का अस्ति इत्यादिकं न ज्ञायते इत्यर्थः। तादृशः त्वं। रात्र्यन्धका मम शय्यायां मा निमङ्क्षसि।
मम शयने मा निमज्जतु इत्यर्थः। मा निमंक्षसि इति पृच्छति सः। शयनं न करिष्यति खलु? एवं प्रश्नः। अत्ता अत्र निमज्जति, श्वश्रूः अत्र शयनं करोति, अहम् अस्मिन् भागे शयनं करिष्यामि। रात्रौ तव किमपि न दृश्यते, रात्रि अन्धः भवान्, तस्मात् कारणात् आवयोः मम अत्तायाः, अत्ता इति संस्कृते अपि भवति, अत्तायाः अथवा मम शयने शयनं मा करोतु इत्यर्थः। गाथा सप्तशत्याः इदं पद्यं, प्राकृतपद्यम्। अत्ता अत्र निमज्जति। पथिका दिवसकाले एव प्रलोकय, दिवसकाले एव एतत् सर्वं पश्यतु, सम्यक् पश्यतु इत्यर्थः, ठीक से देख लो इत्यर्थः। रात्र्यन्धः भवान्, तस्मात् कारणात् आवयोः मम अथवा मम अत्तायाः शय्यायां शयनं मा कार्षीः। इति उक्तवती। इत्यादौ वस्तुध्वनिः अस्ति इति वदति। ईदृशपद्ये वस्तुध्वनिः अस्ति। वस्तुध्वनिः कः अस्ति? प्रकरणपरिज्ञानमस्ति चेत् स्पष्टतया ज्ञायते। गाथा सप्तशत्यां प्रकरणपरिज्ञानम् अस्ति चेदेव ध्वनिः भवति। अत एव सङ्केतनिमित्तकः वाच्यार्थः, मुख्यार्थबाधादिनिमित्तकः लक्ष्यार्थः, प्रकरणादिनिमित्तकः व्यङ्ग्यार्थः इति अस्माभिः उच्यते। प्रकरणादिनिमित्तकः भवति व्यङ्ग्यार्थः, प्रकरणज्ञानमस्ति चेदेव व्यङ्ग्यार्थः स्फुरति, अथवा भिन्नं प्रकरणमस्ति चेत् भिन्नः व्यङ्ग्यार्थः भवति। अत्र या वक्त्री अस्ति तस्याः भर्ता गृहे नास्ति, प्रायः मासकालात् नास्ति, सा किञ्चित् कामपीडिता अस्ति, पुनः तस्याः शीलमपि सम्यक् नास्ति। येन केनापि पुरुषेण सा सङ्गमिच्छति। इदानीं किं जातमस्ति? भर्ता गृहे नास्ति, बहुकालात् नास्ति। रात्रिकाले मम शय्याम् आगच्छतु इति साक्षात् वक्तुं न शक्यते। सा वक्तुं शक्नुयात्, किन्तु श्वश्रूः अस्ति, वृद्धा, पार्श्वे एव अस्ति, आगच्छतु इति वक्तुं न शक्यम्। किन्तु शय्याम् आगच्छतु इति वक्तव्यं। पुनः तस्य भावः अपि तादृश एव अस्ति। यः पथिकः अस्ति सोऽपि तादृशः अस्ति। पथिकानामपि प्राचीनकाले तथा स्थितिः आसीत्। प्रयाणकालः प्रायः मासत्रयपर्यन्तं भवति स्म। तदा तेषामपि प्रियतमादीनां स्मृतिः पुनः पुनः उत्पद्यते स्म। ते अपि कामपीडिताः इव वर्तन्ते स्म। एवमिदानीं समानस्थितिकयोः मेलनं तत्र सञ्जातमस्ति। तस्यापि भर्ता दूरे अस्ति, एषः अपि पत्नीतः दूरे अस्ति। दैवयोगः कीदृशः उत्पन्नः अस्ति? साक्षात् प्रष्टुं वक्तुं न शक्यं। श्वश्रूः वृद्धा अस्ति, अन्यथा किमपि कुर्यात्। तस्मात् एवं वाक्यविन्यासं कृतवती। अन्यथा सायङ्काले सः आगतः अस्ति, तदा शयनस्य का चिन्ता? आगतः अस्ति,
तदा एव कथयति एषा अत्र अहम् इति स्थलं स्पष्टतया निर्दिशति। मम श्वश्रूः यदा पूर्णतया स्वापं प्रविशति तदा शब्दादिकम् अकुर्वाणः भवान् शय्याम् आगच्छतु इत्यर्थः। अत्र अहं शयनं करिष्यामि, अस्माकं शय्यायां शयनं न करिष्यति खलु, मानिमङ्क्षसि मानिमज्जतु इति न उक्तं, मानिमङ्क्षसि न करिष्यति खलु। सम्यक् सा स्थानं प्रदर्शितो, अन्यथा तस्य मुखभावः अपि तथैव अस्ति, मुखभावः सम्यक् गृहीतवत्। तादृशाः जनाः तादृशं चिह्नं सम्यक् गृह्णन्ति। मद्यपायिनः ये वर्तन्ते ते यत्र कुत्रापि गच्छन्तु भारते सम्यक् तत् स्थानमेव गच्छति, यत्र मद्यं लभ्यते तत्रैव गच्छति, कन्फ्यूषन् न भवति। मन्दिरमार्गः च्युतो भवति कदाचित्, मन्दिरः गन्तव्यः कथं गन्तव्यम् इति चेत् पृच्छति, इतस्ततः पृच्छति, किन्तु मद्यापणस्य मार्गः तथा न च्युतः भवति, तत्रैव गच्छति। तथैव एतत् सायङ्काले सः आगतः, आगमनात् परं झटिति एव एष काचित् गृहिणी मम शयनमत्र कथयति चेत् कः सङ्केतः? सः अपि सः श्रोता अपि तादृश एव अस्ति, स्पष्टं ज्ञातवान्, एवमस्ति एवमस्ति। पुनः श्वश्रुवाः अपि संशयः मा भूत् इति कारणात् सा किञ्चित् सम्बोधनं कृतवती रात्र्यन्धका। श्वश्रूः गृहीतवती, ओ सम्प्रति एव एषा इन्स्ट्रक्षन्स् प्रदत्तवती, शयनम् अत्र कर्तव्यम् अत्र एवम् इत्यादि रूपेण। किमर्थम्? एषः रात्र्यन्धः, रात्रौ न दृश्यते, अस्य किमपि न दृश्यते, सम्प्रति एव वक्तव्यं सर्वम् इति कारणात् उक्तवती, भवतु भवतु इति वृद्धा स्वीकृतवती। सा पुनः निमज्जति, शेते इति प्रयोगः नास्ति, निमज्जति। पथिकं प्रति एषा कथयति, निमज्जति सा, तव डौट् एव मास्तु इत्यर्थः। एकवारं शयनं करोति चेत् प्रातःकालपर्यन्तम् एका निद्रा समाप्ता। कीदृशमस्ति? तस्मात् निमज्जति इति प्रयोगः। वस्तुध्वनि इत्यर्थः। रात्रौ श्वश्रू यदा पूर्णतया निद्रां प्रविशति तदा मन्दमन्दं भवान् आगच्छतु इत्यर्थः। वस्तुध्वनिः, वस्तुध्वनेः सम्यक् उदाहरणं गतोस्तमर्कः, किन्तु काव्यरूपेण स्यात्, अस्माकं काव्यरूपेण किञ्चित् भवेत्। गतवर्षे अस्माभिः दृष्टमासीत्, दशाननकिरीटेभ्यः तत्क्षणं राक्षसश्रियः मणिव्याजेन पर्यस्ताः पृथिव्याम् अश्रुबिन्दवः इति। तत्र रामः राक्षसवंशं नाशयिष्यति इति वस्तुध्वनिः। रामः राक्षसवंशं नाशयिष्यति। वस्तु मेटर् ध्वन्यते, तदिदानीं काव्यं वा न वा इति प्रश्नः। आनन्दवर्धनाचार्यमते त्रिरूपः ध्वनिः काव्यात्मा वा केवलं रसरूपः ध्वनिः काव्यात्मा वा इति प्रश्ने सति
त्रिरूपः ध्वनिः काव्यात्मा इति वक्तुं न शक्यं प्रहेलिकादौ अतिव्याप्ते वस्तुध्वनिः अपि काव्यात्मा इति अङ्गीक्रियते चेत् प्रहेलिकादौ लक्षणस्य अतिव्याप्तिर्भवति इति आक्षेपं कृतवान्। किन्तु स्वयमेव कल्पितवान् यदि रसादि रूपमात्रो ध्वनिः काव्यात्मा तर्हि ओमिति ब्रूमः, अङ्गीकारः अस्ति। ध्वनिः काव्यस्य आत्मा सम्यगेव इति उक्तं। तदा ध्वनिकारस्य शिष्याः पृष्टवन्तः, तर्हि वस्तुध्वन्यात्मके काव्ये लक्षणसङ्गमनं न स्यात् खलु, यतोहि रसध्वनिमन्तौ शब्दार्थौ काव्यम् इति भवति। रसात्मकौ शब्दार्थौ काव्यम् इति जातः। वस्तुआत्मकौ शब्दार्थौ अलङ्कारात्मकौ शब्दार्थौ काव्यं न इति सम्भवति खलु। इदानीं काव्यत्वेन गणितं वस्तुध्वनिः अलङ्कारध्वनिः रसध्वनिः इति गणना तु कृता, लक्षणसमन्वयः न सम्भवति खलु इति प्रश्नः। सः प्रश्नकर्ता एवं श्लोकं प्रदर्शितवान्। ईदृशश्लोकेषु वस्तुध्वनिः अस्ति इत्यादौ वस्तुमात्रस्य व्यङ्ग्यत्वे कथं काव्यव्यवहारः, एतत् काव्यं काव्यमिति कथं व्यवहारः शक्यते। लोके तु सहृदयाः एतत् काव्यमिति स्वीकृतवन्तः, किन्तु रस ध्वनिमन्तौ शब्दार्थौ काव्यम् इति लक्षणं स्वीक्रियते चेत् ईदृशेषु अधिकेषु श्लोकेषु काव्यप्रपञ्चे अधिकेषु श्लोकेषु काव्यलक्षणं न सङ्गच्छते। कथं काव्यव्यवहारः इति चेत् न, एवमपि न भवति। अत्रापि रसाभासवत्तया एवेति ब्रूमः। अत्रापि रसाभासः अस्ति इत्येव वयं वदामः। रसः भावः, रसाभासः भावाभासः, भावोदयः भावसन्धिः, भावशान्तिः, भावशबलता इति अष्टौ प्रकाराः सन्ति रसस्य। सर्वे एव रसाः। अत्र भावाभासः इति कश्चन प्रकारः अस्ति, न अत्र रसाभासः इति प्रकारः अस्ति। अस्मिन् पद्ये अत्र निमज्जति इत्यादि भवति। रतिः यत्र अनौचित्येन प्रवर्तते रतिः, तत्र शृङ्गार रस आभासः, शृङ्गार आभासः रतिः तत्र अत्र तथैव अस्ति। काचित् नारी परपुरुषेण साकं सङ्गं कर्तुम् इच्छति चेत् औचित्येन प्रवृत्तिः नास्ति रतेः, अनुचिततया प्रवृत्तिः अस्ति, असम्बद्धतया प्रवृत्तिः, रसाभासः शृङ्गाराभासः अस्ति। तस्मादिदं काव्यमेव इति तं श्लोकम् उद्दिश्य एकम् ओपिनियन् प्रदत्तवान् दर्पणकारः। न, त्वया उक्ते श्लोके अपि शृङ्गाराभासः अस्ति इति कारणात् काव्यमेव तत्। रसः रसाभासः, भावः भावाभासः, रसा एव सर्वे। रस्यते इति व्युत्पत्तिः सर्वत्र अन्वयति, अग्रे सः प्रदर्शयति। रसाभासः अपि रस एव। रसाभासस्तु अस्ति श्लोके इति कारणात् तस्य श्लोकस्य काव्यत्वं भवत्येव। अत्रापि रसाभासवत्तया एव इति ब्रूमः। अत्रापि अस्मिन् श्लोके अपि रसाभासवत्वे
वत्वेन एव काव्यत्वम् अस्ति इत्येव वयं वदामः। अन्यथा किं भवति? देवदत्तो ग्रामं याति इति वाक्ये तद्भृत्यस्य तदनुसरणरूपौ व्यङ्ग्यावगतेरपि काव्यत्वं न स्यात्। दर्पणकारः अन्यदाक्षिप्तः। अन्यथा किं भवति? देवदत्तः इति कश्चन स्वामी आसीत्। सः कदाचित् पुरप्रदेशं गतवान्। पूर्वकाले केचन स्वामिनः किं कुर्वन्ति स्म? यत्र कुत्रापि गमनावसरे एकं वा द्वौ वा भृत्यं स्वीकृत्य गच्छति स्म। भृत्येन साकं यत्र कुत्रापि कश्चन पार्श्वे भृत्यः भवति। आवश्यको वा न वा स तु भवेत्। तथा गच्छन्ति स्म। कश्चन धनिकः कोऽपि पुरप्रदेशं गतवान्। देवदत्तः इति कश्चन धनिकः आपणेषु यत् क्रेतव्यमस्ति आसीत् तत्सर्वं क्रीतवान्। सम्भाषणादिकं जातं किञ्चित् कालपर्यन्तं। तावत्पर्यन्तम् एषः भृत्यः पार्श्वे स्थितः पश्यति, ततः बिल्डिंग पश्यति, वाहनादिकं पश्यति। अस्य कार्यं नास्ति। ज्येष्ठैः साकं सम्भाषणं कुर्वन्नस्ति अयं धनिकः स्वामी। एषः कुत्रचित् पश्यन्नस्ति, इतः स्वामी गतवान्। भृत्यः तत्रैव स्थितः। आपणिकः तदा उक्तवान्, देवदत्तो ग्रामं याति। कः भावः? त्वमपि तम् अनुसर। त्वं भृत्यः खलु, तेन सार्धमागतः। देवदत्तो ग्रामं याति इति उक्तवान्। एषः दृष्टवान्, सत्यं गच्छन्नस्ति तत्र। मयापि गन्तव्यं। व्यङ्ग्यार्थः। देवदत्तो ग्रामं याति इति वाक्ये तद्भृत्यस्य तदनुसरणरूपौ व्यङ्ग्यावगतिः अस्ति खलु। तदनुसरणरूप व्यङ्ग्यप्रतीतिः अस्ति। तस्मात् कारणात् व्यङ्ग्यप्रतीतिकारणात् तद्वाक्यमपि काव्यं स्यात्। देवदत्तो ग्रामं गच्छति इत्यपि वाक्यं काव्यं स्यात्। वस्तुध्वन्यात्मकौ शब्दार्थौ अपि काव्यमिति स्वीक्रियते चेत् देवदत्तो ग्रामं याति इति वाक्यमपि काव्यं भवेत् तव पक्षे, तव मतेन। दर्पणकारः तस्य पक्षे एव किञ्चन दोषम् उद्घाटितम्। वस्तुध्वन्यात्मकौ शब्दार्थौ काव्यम् इति लक्षणं स्वीक्रियते चेत् देवदत्तो ग्रामं याति इत्यत्र देवदत्तमनुसर इति व्यङ्ग्यार्थः अस्ति। तस्मात् कारणात् देवदत्तो ग्रामं याति इति वाक्यमपि काव्यमिति स्वीकरणीयं। किन्तु सहृदयाः तत् काव्यमिति न मन्यन्ते। सहृदयाः न स्वीकुर्वन्ति। वृथा तत् किमुच्यते, शुष्कलक्षणं भवति। तार्किकाणां काचित् शुष्कप्रक्रिया लोके तथा नास्ति। तर्कशास्त्रे तदस्ति, तथा भवति। अनुभवसिद्धः अर्थः अयं न भवति। अनुभवसिद्धम् अर्थं यत् न प्रतिपादयति तत् शास्त्रं न भवति। अनुभवसिद्धमर्थं यत् प्रतिपादयति तदेव शास्त्रं भवति। यत्किञ्चित् प्रतिपादनं न्यायशास्त्रे घटनिर्माणं कथमित्येत् कपालद्वयसंयोगेन इति। कपालद्वयसंयोगेन घटः निष्पद्यते इति उच्यते। एवम् एकं पीस् भवति, एवम् एकं पीस् भवति। कुम्भकारः किं करोति? एवं पीस् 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 उत्पादयति। परस्मिन् दिने किं करोति? जॉइंट करोति।
कपालद्वय संयोगेन घटः कुत्र अस्ति तार्किकाणां कलशोत्पादनस्य फैक्टरी आसीत् तत्र इत्थमासीत् अन्यत्र तादृशं कंपनी नास्ति सामान्यतः अन्येषां परमिशन् भवति अथवा ऐडिया नास्ति तार्किकास्तु इत्थमेव कथयति एवम् अनुभवविरुद्धं तत् शास्त्रं न भवति एवमेव वस्तुध्वन्यात्मकं देवदत्तः ग्रामं गच्छति इति वाक्यं काव्यमिति स्वीक्रियते एवमेव शुष्कं भवति शुष्कपाण्डित्येन तत् लक्षणमिति हठात् स्वीकृतं भवति अनुभवः तथा नास्ति तदा आनन्दवर्धनाचार्यस्य शिष्याः ब्रूयुः अरे अस्तु तदपि काव्यं भवतु देवदत्तो ग्रामं गच्छति काव्यं भवतु तव का क्षतिः धनं क्षीयते वा तव कोशे भवतु अस्तु इति चेत् तत् काव्यमस्तु इति चेत् न तथा वक्तुं न युक्तं रसवतः एव काव्यत्व अङ्गीकारात् रसशालिनः शब्दार्थद्वयस्य एव काव्यत्वं स्वीकृतमस्ति सर्वत्र तत् सर्वं प्रदर्शयिष्यते इदानीं रसयुक्तस्य एव शब्दार्थद्वयस्य काव्यत्वम् अङ्गीकृतमस्ति सर्वत्र काव्यस्य प्रयोजनं तत् विस्तरेण प्रदर्शयति काव्यस्य प्रयोजनं हि रसास्वाद सुख पिंडदान द्वारा वेदशास्त्र विमुखानां सुकुमारमतीनां राजपुत्रादीनां विनेयानां रामादिवत् प्रवर्तितव्यं न रावणादिवदिति कृत्याकृत्य प्रवृत्ति निवृत्त्युपदेशः इति चिरन्तनैरपि उक्तत्वात् काव्यस्य प्रयोजनं किम् इति परमार्थतः काव्यस्य किं प्रयोजनं किं कः परमार्थः किमर्थं काव्यं लोके सृज्यते काव्यस्य फलं किम् इति प्रश्ने सति एवमुच्यते प्राचीनाः इत्थमुक्तवन्तः चिरन्तनाः नाम प्राचीनाः तैः अपि इत्थम् उक्तत्वात् एवम् उक्तम् इति हेतोः एवं कारणात् किमुक्तं तैः काव्यस्य प्रयोजनं हि रसास्वाद सुख पिंडदान द्वारा रस आस्वाद सुखम सुखमेव पिंड लड्डू वत् स्वीक्रियते रसास्वाद सुख पिंडदान द्वारा पिंडदान श्राद्ध पिंडदानं न एतत् रसास्वाद सुख पिंडदान श्राद्ध पिंडदानम् अस्माभिः तत् भोक्तुं न शक्यते रसास्वाद सुखपिण्डः तद्वारा वेदशास्त्र विमुखानां वेदशास्त्रेभ्यः ये पराङ्मुखाः सन्ति वेदशास्त्रादीनाम् अध्ययनं ये न कृतवन्तः विमुखाः तेषां सुकुमारवतीनां मन्दबुद्धीनाम् इत्यर्थः कोमलबुद्धीनां मन्दबुद्धीनां राजपुत्रादीनां राजपुत्रादयः ये भवन्ति ते तथैव बाल्यकालात् ऐश्वर्येण एव वर्धिताः गर्भेश्वरत्वं गर्भतः एव सः स्वामी ईश्वरः बहुमूर्खः भवति महान् मूर्खः भवति सम्यक् दृष्टान्तः सम्प्रति अस्ति राहुल गांधी समीचीन दृष्टि जीवद्दृष्टान्तः
राजपुत्रादीनां विवेकः सम्यक् न भवति। तो बाल्यकालात् केवलम् आर्डर् आर्डर् आर्डर्, तस्मात् किमपि न ज्ञायते, कामन् सेन्स् न भवति। किञ्चित् व्यत्यस्तं भवति चेत् दुर्वासा इव क्रुद्धः भवति। किञ्चित् व्यत्यस्तमेव, पुनः यत्किञ्चित् उक्तं चेत् अन्यथा स्वीकृत्य कोपमेव कुर्वन्ति। यतोहि सर्वे तेषां दोषं सहमानाः जीवन्ति। भवतु भवतु इति तादृशाः ते जनाः। राजपुत्र तेषां विवेकः न भवति। ते विनेयाः। विनेयाः नाम शिक्षणयोग्याः, ट्रैनिंग प्रदातुं ते योग्याः, न ट्रैनिंग प्राप्तुं योग्याः। विनयः। विनयः इति शब्दस्य अर्थः तस्य किमुच्यते, बोध उत्पादनेन तस्मिन् सभ्यतायाः जननं विनयः। विनयाधिकरणम् इति अर्थशास्त्रे अस्ति। विनयाधिकरणं प्रथममेव अस्ति। पश्यन्तु, यथा कश्चन गोवृषभः भवति, वृषभः ऑक्स इत्युच्यते खलु इंग्लिश मध्ये, वृषभः, सः पूर्वम् अत्यन्तं गर्वितः, बलिष्ठः, अहं किमपि करिष्यामि इति चिन्तयति। किञ्चित् कालानन्तरं किं कुर्वन्ति, तं कुत्रचित् नयन्ति। किञ्चित् ट्रैनिंग कोर्स भवति तस्य, तत्र तस्य सम्यक् ताडनादिकं भवति। अत्र एतत् नाससिकायां रन्ध्रं कृत्वा एतत् स्थापयन्ति खलु, चैन्वत्, रज्ज्वा अत्र बन्धनं कुर्वन्ति। यत्किञ्चित् करोति तदेव गृह्णाति। एवं शिक्षणं दीयते। ततः परं कृषिकार्यार्थं नियुज्यते सः, तत्र किमपि सः अन्यथा करोति, तदा मारयति। एवं कृत्वा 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 तस्य सम्यक् ट्रैनिंग ददाति। ट्रैनिंग यदा पूर्णतया अभवत् तदा अत्र आगच्छतु चेत् अत्र आगच्छतु, एवं गच्छतु, वा हू वा इति ध्वनिना एव सर्वं ध्वनिना एव एवं ध्वनिः उच्यते, सः शृणोति। पूर्वं बहु गर्विष्ठः आसीत्, पूर्वं सः अत्यन्तं मूर्खः, सम्प्रति विनीतो जातः। पूर्वं सः विनेयः आसीत्, इदानीं विनीतः जातः। विनयः तस्मिन् उत्पन्नः। बोधपूर्वकं सभ्यतायाः उत्पादनं जातः। बोधपूर्वकसभ्यता एव विनयः इत्युच्यते। राजपुत्रादयः विनेयाः। राजपुत्रः पुत्राः मूर्खाः इति कारणादेव विष्णुशर्मा पंचतंत्र कथाग्रन्थं कृतवान्, तेषां विवेकार्थमेव कृतवान्। केवलं राजपुत्राणाम् इत्येव नार्थः, तादृशानां येषां केषांचित् भवति, वेदशास्त्रहीनानां विनेयानां किं वक्तव्यमस्ति, रामादिवत् प्रवर्तितव्यम्। श्रीरामादयः यथा प्रवृत्तिं जीवनं कृतवन्तः तथा जीवनीयं, न रावणादिवत् इति कृत्याकृत्य प्रवृत्ति निवृत्त्युपदेशः। कृत्येषु कर्तव्यकर्मसु प्रवृत्तिः, अकृत्येभ्यः अकर्तव्येभ्यः कर्मभ्यः निवृत्तिः, तथा निवृत्ति विमुखता निवृत्ति, एतयोः बोधनं काव्यस्य परमं प्रयोजनं। जीवन विवेक उत्पादनमेव काव्यस्य परमं प्रयोजनं।
गतवर्षेपि अस्माभिः दृष्टमासीत् बोधः मोदः इति। बोधः कीदृशः? सत्प्रेरणात्मकः बोधः इति दृष्टमासीत्। बोधस्य तात्पर्यं तत्रैव। वृथा बोधः किमर्थम्? शास्त्रं वृथा भित्तिका श्वेता अस्ति इत्यादिकमर्थं न प्रतिपादयति, तादृशमर्थं न प्रतिपादयति, सत्प्रेरणार्थकम् अर्थमेव प्रतिपादयति। तस्मात् शास्त्रम्। वेदः तथैव करोति। वेदस्य सहायानि कानिचन शास्त्राणि सन्ति, ते अपि वेदमाध्यमेनैव परमार्थं प्रतिपादयति, स्वयं न प्रतिपादयति। उदाहरणं व्याकरणशास्त्रं। व्याकरणशास्त्रे जीवनबोधः कोऽपि नास्ति, किन्तु व्याकरणस्य स्वामी वेदः खलु, वेदमाध्यमेन जीवनं प्रतिपादयति इत्यर्थः। स्वयं बोधकत्वं नास्ति। व्याकरणेन मोक्षः प्रतिपाद्यते इति किमपि वैयाकरणाः कथयन्ति स्वप्रतिष्ठार्थम्। अयं वादः शुष्कः इति ते एव जानन्ति, स्वयं जानन्ति, तस्मात् अस्माभिः वक्तव्यं किमपि नास्ति। चिरन्तनैरपि एवमुक्तम्। रामादिवत् प्रवर्तितव्यं न रावणादिवदिति कृत्याकृत्य विवेकः कथं क्रियते? रसास्वादद्वारा क्रियते, विथ एन्जॉयमेंट इत्यर्थः। बोधः दीयते अत्र विथ एन्जॉयमेंट। वृथा न। अस्माभिः स्मृतेरध्ययनं क्रियते चेत् तत्र शुष्कमार्गेण बोधः भवति, आनन्दमार्गेण बोधः न भवति। रसास्वादसुखपिण्डदानद्वारा वेदशास्त्रविमुखानां सुकुमारमतीनां राजपुत्रादीनां विनेयानां रामादिवत् प्रवर्तितव्यं न रावणादिवदिति कृत्याकृत्यप्रवृत्तिमृत्युपदेश इति चिरन्तनैरपि उक्तत्वात्। चिरन्तनैः प्राचीनैः अपि इत्थमेव उक्तमस्ति इति कारणात् रसयुक्तस्य शब्दार्थद्वयस्य एव काव्यत्वम् अङ्गीकरणीयम्। तथा च आग्नेयपुराणेऽप्युक्तम्। चिरन्तनैरुक्तम् इत्यत्र किमपि प्रमाणं प्रदर्शनीयं खलु। आग्नेयपुराणेऽप्युक्तम्। वाग्वैदग्ध्य प्रधानेपि रस एवात्र जीवितम्। वैदग्ध्यं नाम चातुर्यं, प्रावीण्यं, वैदुष्यम् इत्यर्थः। वैदग्ध्यं चातुर्यम् इत्यर्थः। वाग्वैदग्ध्य प्राधान्ये वाग्वैदग्ध्य प्रधानं काव्यं। तत्र वाक्चातुर्य प्रधानतया काव्यं दृश्यते। वाक्चमत्कारः तत्र प्रधानतया दृश्यते। स्थूलदृष्ट्या तथैव भवति। वाक् वैदग्ध्य, वाक् वैदुष्य प्राधान्ये सत्यपि अत्र रस एव जीवितम्। जीवितं नाम रस एव प्राणः अस्य। येन केनचित् मूर्खेण न उक्तम्। अग्निपुराणकारः भगवान् व्यासः अग्निपुराणे उक्तवान् वाग्वैदग्ध्य प्रधानेपि रस एवात्र जीवितम्। अग्निपुराणे साहित्यशास्त्रस्य प्रकरणमेव अस्ति एकम्। अग्निपुराणे अस्ति तत् रस गुण रीत्य अलङ्कारादीनां विस्तरेण प्रतिपादनं दृश्यते। अग्निपुराणं तु व्यासकृतम्, अलङ्कारिकैः न कृतम्। सः उक्तवान् एव रस एव जीवितम्। वाक्चमत्कारः प्रधानतया स्यात्। वाग्वैदग्ध्य प्रधाने काव्ये रस एव जीवितम् इति आग्नेयपुराणेऽप्युक्तम्। व्यक्तिविवेककारेण युक्तम्। व्यक्तिविवेककारः भवद्भिः ज्ञायते वा? व्यक्तिविवेककारः व्यक्तिविवेककारेण महिमभट्टः इति श्रुतवान् वा?
महिमभट्टः, भवान् न श्रुतवान्? महिमभट्टः, महिमभट्टः न श्रूयते इति मा कथयतु। कश्मीरदेशे कश्चन दशमशतके महिमभट्टः आसीत्। महिमभट्टस्य कीर्तिः सर्वत्र प्रसृता आसीत्। कश्चन गत्वा पृच्छति, महिमभट्टस्य गृहं कुत्र इति पृच्छति। महिमभट्टस्य गृहं कुत्र? मार्गे, कश्मीरदेशे। दूरदेशात् कोऽपि समागतः पृच्छति। तदा सः उक्तवान्, हे पुनः मा पृच्छतु एवं, भवतु इदानीं भवान् इत्थमेव गच्छतु, तावत्पर्यन्तं भवान् गच्छतु, तत्र कानिचन गृहाणि दृश्यन्ते, तत्र कस्यचित् गृहस्य पुरस्तात् आम्रवृक्षः अस्ति, गेट् पार्श्वे एव। आम्रवृक्षोपरि शुकाः अन्ये अन्ये पक्षिणश्च तिष्ठन्ति, ते अपि जैमिनिसूत्राणि पठन्ति। जैमिनिसूत्राणि, अथातो धर्मजिज्ञासा। तदेव महिमभट्टस्य गृहम्। मीमांसाशास्त्रे प्रतिष्ठितमहाजनः भवति महिमभट्टः। सः व्यक्तिविवेककारः। कीदृशः स्यात्? जैमिनिसूत्राणि तस्य गृहपरिसरे पक्षिणः अपि अभ्यस्तवन्तः। शिष्यान् सः अध्यापयति स्म, शुकाः अपि पठन्ति स्म। सः व्यक्तिविवेककारः। अलङ्कारशास्त्रेपि ग्रन्थं कृतवान्, व्यक्तिविवेकः इति ग्रन्थः। व्यक्तिर्नाम व्यञ्जनावृत्तिः इत्यर्थः। तेनाप्युक्तं काव्यस्य आत्मनि अंगिनी, अत्र संगिनी इति प्रदत्तं। किमस्ति तत्र? अंगिनी इत्येव, संगिनी इति न भवति। किमस्ति? अंगिनी। काव्यस्य आत्मनि अंगिनी रसादिरूपे न कस्यचित् विमतिः। तत्र किमस्ति? तथैव अस्ति खलु। काव्यस्य आत्मा अंगी रसादिरूपः इत्यत्र कस्यचिदपि विप्रतिपत्तिः नास्ति। काव्यस्य आत्मा अंगी प्रधानः, रसादिरूपः, रसः भावः इत्यादि रूपः, सः काव्यस्य आत्मा इत्यत्र कस्यचिदपि विदुषः पंडितस्य विप्रतिपत्तिः वैमत्यं नास्ति। वैमत्यं नास्ति, तत्र सर्वे अंगीकुर्वन्ति इत्यर्थः। रसः एव काव्ये आत्मा भवति इत्यत्र कस्यचिदपि विप्रतिपत्तिः नास्ति। काव्यस्य आत्मनि अंगिनि रसादिरूपे न कस्यचित् विमतिः। व्यक्तिविवेककारेरप्युक्तम्। अलङ्कारिकाः केवलं कथयन्ति इति पूर्वमुक्तवान्। रामादिवत् प्रवर्तितव्यं न रावणादिवत् कृत्याकृत्य विवेकनिवृत्त्युपदेशतु एवमुक्तवान् पूर्वम्। अलङ्कारिकैरुक्तं चेत् किं भवति? स्वशास्त्रप्रशंसा इति भवति। तस्मात् किं कृतवान्? अग्निपुराणवाक्यम् उद्धृतवान्। तेनापि तथा उक्तं। सः महर्षि इदानीम् अन्यशास्त्रे प्रसिद्धस्य पण्डितस्य वाक्यमुद्धरति। अलङ्कारिकाः एव केवलं न कथयन्ति, अन्येपि कथयन्ति। रस एव जीवितं, रस एव प्रधानः काव्ये। ध्वनिकारेण उक्तं। ध्वनिकारः आनन्दवर्धनाचार्यः, तेनापि उक्तमस्ति न हि कवेः इति वृत्तमात्र निर्वाहेण आत्मपदलाभः। ध्वन्यालोके अस्ति एतत्। इति वृत्तमात्र निर्वाहेण,
कवेः आत्मपदलाभः न भवति। कश्चन केवलम् इतिवृत्तं करोति। रामः इति आसीत्, सः अस्य पुत्रः आसीत्, एवं कृतवान्, वनं गतवान्, एवं हिस्टरी इत्युच्यते खलु अस्माभिः, इतिहासः, इतिवृत्तम्, एवं जातम् इति निरूपणम् हिस्टरी इत्युच्यते। केवलम् इतिहास निरूपणेन कवेः कवित्व पदलाभः न भवति। सरसवाक्यविन्यासं करोति चेदेव कवेः कवित्वपदलाभः। आत्मपदलाभः नाम कवेः कविः इति पदप्राप्तिः। स्वपदलाभः, आत्मपदलाभः, स्वपदलाभः। कवेः स्वपदं किं? कविः इति पदं खलु। तदेव उक्तं, कवेः इतिवृत्तमात्रनिर्वाहेण आत्मपदलाभः न भवति। तर्हि सरसतया वर्णनं कर्तव्यम् इति तत्र सोऽप्युक्तः। सरसवर्णनं नास्ति चेत् काव्यं न भवति। काव्यप्रकाशकारादयः सगुणा गुणा इति किमपि अन्यथा ज्येष्ठानां दोषः गुणः इति सर्वैः उच्यते, तथा न वक्तव्यम्। काव्यप्रकाशकारः दोषमेव उक्तः, न संशयः। दोषमुक्तवान्, किं कुर्मः? अरे गौतमप्रभृतः एव दुष्टमुक्तवन्तः। गौतमप्रभृतयः, ईश्वरकृष्णादयः अपि दुष्टमेव उक्तवन्तः। काव्यप्रकाशकारः कुत्र तिष्ठति? ईश्वरकृष्णः सांख्यकारिका ग्रन्थकर्ताय अस्ति, सोऽपि सांख्यशास्त्रम् अन्यथा एव उक्तवान्। अत एव शंकराचार्याणां भाष्यग्रन्थेषु ते सर्वे खण्ड्यन्ते। किमर्थं खण्ड्यन्ते? दुष्टमुक्तवन्तः, अत एव खण्डनं प्रवर्तते भाष्यग्रन्थेषु। वृथा खण्डनं न क्रियते शंकराचार्यप्रभृतिभिः। काव्यप्रकाशकारः मनुष्यमात्रस्य दोषः भवति। न हि कवेः इतिवृत्तमात्रनिर्वाहेण आत्मपदलाभः इतिहासादेरेव तत् सिद्धे। इतिहासादिग्रन्थेभ्यः एव तत् सिद्ध्यति खलु। इतिवृत्तज्ञानं हिस्टरी ग्रन्थादेव ज्ञायते। इतिहासज्ञानार्थं काव्याभ्यासः न, इतिहासज्ञानार्थं काव्याभ्यासः कुत्रापि नास्ति। इतिहास प्रतिपादक ग्रंथतः एव तत् सिद्धे, तत् सिद्ध्यति इति कारणात्। इतिवृत्तमात्रं कविः ग्रन्थे निर्वहति चेत् सः कविः इति न उच्यते इत्यर्थः। तस्य आत्मपदलाभः, स्वनामधेयं कविः कविः इति पदलाभः तस्य न भवति। यदि सरसं कथयति तर्हि भवति। रसः प्रधानः इति लब्धं तर्हि इदानीं पूर्वपक्षी समीचीनं प्रश्नमेकम् उत्पादितवान्। ननु तर्हि प्रबन्धान्तर्वर्तिनां केषांचित् नीरसानां पद्यानां काव्यत्वं न स्यात्। सत्यं, तद् बहु समीचीनं प्रश्नं पृष्टवान्, सम्यक् पृष्टवान्। किञ्चित् काव्यं भवति। वयं कुमारसम्भवं स्वीकुर्मः। अस्त्युत्तरस्यां दिशि देवतात्मा इति आरभ्यते। एवं बहवः श्लोकाः भवन्ति। प्रबन्धः नाम समग्रं काव्यं। प्रबन्धशब्दस्य अर्थः पूर्णः ग्रन्थः। समग्रे ग्रन्थे सर्वे श्लोकाः सरसाः न भवन्ति। सर्वेषु श्लोकेषु न भवति रसः, न भवति। मध्ये मध्ये केषुचित् श्लोकेषु एवमेव भवति रसः। इदानीम् अत्रैव प्रश्नं कुर्वन्नस्ति पूर्वपक्षी,
प्रबन्धस्य मध्ये वर्तमानानां केषांचित् नीरसानां रसहीनानां पद्यानां काव्यत्वं न भवति खलु। सरसौ शब्दार्थौ काव्यम् इत्यभिप्रायः। दर्पणग्रन्थकाण्डस्य आशयः अस्ति सरसौ शब्दार्थौ एव काव्यम्। वस्तुध्वन्यात्मकौ अपि शब्दार्थौ काव्यमित्यङ्गीक्रियते चेत् रामो ग्रामं गच्छति इत्यादि वाक्यस्यापि काव्यत्वं सम्भवेत्। एवं स्वीक्रियते चेत् इदानीं किं जातं, सर्वे श्लोकाः न सरसाः, सर्वे श्लोकाः न सरसाः। तदा किं जातं, कालिदासस्य काव्ये अकाव्यान्यपि सन्ति इति भवति। तथा लक्षणं स्वीक्रियते चेत् प्रबन्धान्तर्वर्तिनां, प्रबन्धः नाम महाग्रन्थः, महाकाव्य, समग्रकाव्यं, तस्य अन्तः वर्तमानानाम्, अन्तर्वर्तिनां नाम अन्तः मध्ये वर्तमानानां केषाञ्चित् नीरसानां पद्यानां रसहीनानां पद्यानां काव्यत्वं न स्यात्, काव्यत्वं न भवेत् इति चेन्न न भवति। तथा काव्यत्वं न स्यादिति शङ्का खलु, तथा शङ्का न करणीया।